ॐ श्री ं श्रीशिवाष्टोत्तरशतनामावली ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः वामदेवाय नमः वों विरूपाक्षाय नमः वों कपद्दिने नमः वो नीललोहिताय नमः वों शङ्कराय नमः वं सोलपानिने नमः वों कट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ सिपिविष्टाय नमः ॐ अम्बिकानादाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ं सितिकण्ठाय नमः वों शिवाप्रियाय नमः वों बुग्राय नमः ॐ कपालिने नमः ॐ कामारिने नमः वों मन्दकासुरसूदनाय नमः ओं गङ्गाधराय नमः ओं ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिदये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणिने नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः वों भस्मोद्दूलिविग्रहाय <थ्रिपुरांता> नमः <नमाहां> वों सामप्रियाय नमः <नमाहां> वों सर्वमयाय नमः वों, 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 सर्वमया वों त्रयीमूर्तये नमः ॐ मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्माय नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदा शिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनादाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेताय नमः ॐ दुर्दर्शाय नमः ॐ गिरिशाय नमः ॐ गिरीशाय नमः ॐ मानगाय नमः वं भुजङ्गभूषणाय नमः ॐ वर्गाय नमः ओं गिरिध्वनिने नमः ओं गिरिप्रियाय नमः ॐ कृत्तिवासाय नमः ॐ पुरारातये नमः वों भगवते नमः ॐ प्रमदाधिपाय नमः ं मृत्युञ्जयाय नमः वं सूक्ष्मतनवे नमः वो जगद्व्यापिने नमः वो जगद्गुरवे नमः वं व्योमकेशाय नमः वों महासेनजनकाय नमः वं चारुविक्रमाय नमः वं रुद्राय नमः वों भूतपतये नमः वों स्थानवे नमः वं महिर्बुध्नाय नमः वों दिगम्बराय नमः वं अष्टमूर्तये नमः वं अनेकात्माय नमः वों सात्विकाय नमः वं शुद्धविग्रहाय नमः वो शाश्वताय नमः ं कण्डपरशवे नमः वो अजाय नमः वों पास्यविमोचकाय नमः वों मृडाय नमः वों पशुपतये नमः वों देवाय नमः वों महादेवाय नमः वों अव्ययाय नमः वों हरये नमः वों पूषदन्तभिदे नमः वं अव्यग्राय नमः वों दक्षाध्वरहराय नमः वं हराय नमः वं बगनेत्रभिदे नमः वं अव्यक्ताय नमः वं सहस्राक्षाय नमः वो सहस्रपादवे नमः वं अपवर्गप्रदाय नमः वं अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः